हरि ओम। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः। सर्वः शिवस्थानुर्भूतादिरनिधिरव्ययः संभवो भावनो भरता प्रभव प्रभुरीश्वरः। स्वयंभुः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रिकुब्धामं पवित्रं मंगलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिस्य सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः। अमृतः शाश्वतस्थानुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टांश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अणगो विजयो चेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः। अतीन्द्रियसंग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशः वपुः श्रीमान् अमेयात्मा महादृदृक्। महेश्वासो महीभरता श्रीनिवासः सतांगतिः। अनिरुद्धो सुरानन्दो गोविन्दो गोविन्दां पतिः। मरीचिरदम्नो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः। निमिषो निमिषस्त्रग्वि वाचस्पतिरुदारधिः। अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः। अह संवर्तको वह्निरनिलो धरणिधरः। सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः। सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बहद्रूपः सिपिविष्टः प्रकाशनः। ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः। रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशु भास्कर। थोडं मागं घेता का, एक राहिला. चंद्रांशु भास्कर द्युतिः अमृतांशु शुद्भा भवो भानु शशिबिंदु सुरेश्वरः औषधं जगतः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रदः प्रभुः युगादिकृत युगावरतो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टश्च शिखण्डी नृषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः करू का? अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपाननिधिरधिष्ठानम् अप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवानः वासुदेव भानुरधिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलशतावरतः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महरुद्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्वो भीमसमयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः अतुलः विक्षरो रोहितो मार्गो हेतुर्दामोदर सह महीधरो भागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं करता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परऋद्धिः परमस्पष्ट तुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतः सुदर्शनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नरतो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भुर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्रिक्षमः क्षामः समिहनः यज्ञयुज्यो महेजश्च कृतः सत्रं सतां गतिः सर्वदर्शि विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरुत मनोहरोजित क्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मकृत् धर्मी सदसतक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गविस्तनेमि सत्त्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारसात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मित विक्रमः अम्बो निधिरनन्तात्मा महोदधिशयन्तकः अजो महारहः स्वाभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। दादा झाला महावराहो गोविंद सुषेणः कनकांगदी गुह्य गभीरो गहन गुप्तश्चक्रागदाधरः वेदास्वांगजितः कृष्णो दृढ संकर्षणोच्युतः वरुणो वारुण वृक्ष पुष्कराक्षो महामनः भगवान भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमो वसुधन्वा खंड परशुर्दारुणो द्रविणप्रद द्विस्पृक् सर्वदृग्व्यासो वाचस्पतिर्योनिज त्रिसामा सामग सामा निर्वाणं भेषजं विषं संन्यासकृच्छं कृच्छमशान्तो निष्ठा शान्तिः परायणं शुमाग शान्तिदसृष्टा कुमुद कुवलेशः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवरति निवृत्तात्मा संक्षिप्त सेमकृच्छिव श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर शय्य श्रीमालोकात्रयश्रयः स्वाक्षस्वंगशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय। उदीर्णः सर्वतश्चक्षुरनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चिस्तः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केश्या हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश वपुर्विष्णुर्वीरोऽनन्तो धनञ्जय ब्रह्मणो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवरधनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भुति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सूयामुनः भूतावासो वासुदेव सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिव्यक्तः शतमूर्तिशताननः एको नैकस्वः कः किं किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः वरांगश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशिरचलश्चलः। लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वश्रुतभृतां वरः प्रहग्रो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः अर्को वाजस्नशृंगी जयंत सर्वविजयी स्वर्णबिन्दुरक्षोभ्यः सर्ववागीश्वर वागीश्वरेश्वर महारुद्धो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतो अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापणः। न्योग्रोधोदुम्बरोऽश्वत्थः चाणूरान्द्रणिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तयधाः सप्तवाहनः। अमूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः। अनुर्वृत्पुरुषस्थूलो गुणभृन्निर्गुणो महान्। अधृतस्वधृतस्वाश्यः प्राग्वंशो वंशवर्धनः। भारभृत् कथितो योगी योगी सर्वकामदः। आश्रमश्रमणश्यामः क्षामः सुपर्णो वायुवाणः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजिता सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः। अभिप्रायः प्रियार्होरः प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनंतो हुद्भुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधीष्ठानमद्भुतः। सनातनतमः कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरुद्रः कुण्डलिश्चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसह शिशिरः शर्वरिकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनां वरः। विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः। श्लोक बदला दादा। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुरुचिराङ्गदः। जननो जन्मादि भीमो भीम पराक्रमः। आधार निलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पनः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवहणः। यज्ञभृद् यज्ञकृद् यज्ञि यज्ञभुग् यज्ञसाधनः। यज्ञातकृद् यज्ञगुह्यम् अन्नमन्नाद एव च। आत्मयोनिस्वयं जातो वैखाणः समागायनः। देवकीनन्दः सृष्टा क्षितिशः पापनाशनः। शङ्खभ्रूनन्दकिश्चक्री शारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। शङ्खभ्रूनन्दकिश्चक्री शारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुधा ॐ नमः। जय श्री कृष्णा भाई। रसस्कारो भूत भव्य भवत् प्रभुः। भूत भूत भावो भूतात्मा भूत भावनः। भूतात्मा परमात्मा च मुक्तानां परमगतिः। अव्ययः पुरुषः साक्षी क्षेत्रो योग्यं खेर एव च। एव च। योगो योगो विदान्नेता प्रधानः पुरुषेश्वरः। नरसिंहा बाहुसीमान् केशवः पुरुषोत्तमः। सर्व सर्व शिवस्तानुर्भूतानि भूतानिधिरप्यः। संभवो भावन भर्ता प्रभव प्रभुरेश्वरः। स्वयं स्वयं शम्भुरादित्या पुष्करक्षमासनः। अनादिनिधो धाता विधात्मा धातुरात्मः। अप्रमेय ऋषिकेश पद्मनाभ नरप्रभुः। विश्वकर्मा मनस्वस्ता स्तविस्वस्तस्तविरुद्धिरवः। आग्रह श्वासस्ताणो आग्रह श्वासस्तकृष्णालोहिताख्य प्रत्यादनः। प्रभुतश्रीभूतात्मा पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राण ज्येष्ठ श्रेष्ठ प्रजापतिः। हिरण्यगर्भ भूगर्भ माधव मधुसूदनः। ईश्वरः विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तम दुराधक्ष कृतगः कृतिरात्मनः भवान्। सुरेशः शरणं शर्मा विश्वरेतः प्रजाभवः। अहं सस्तरस्वत्व्यालः प्रत्यय सर्वदर्शनः। अजः सर्वेश्वरः सिद्धि सिद्धि सर्वादिरक्षितः। विश्वाकबीरः मेयात्मा सर्वयोगा निष्ठतः श्रुतः। वसु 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 मनः सत्या समात्मा समितः समः। अमघः पुण्डरीकाख्य भुषः कर्मा भुषाकृतिः। रुद्र बहुशिरा प्रभृ विश्ववनिस्तुतिश्रवः। अमृतः शाश्वतस्ताणो वरारोह महातपः। सर्व सर्व विभान विश्वसेना जनार्दनः। वेदो वेदो वेदं वेदोऽङ्गो वेदवित् कविः। लोकदक्ष सुरादक्ष धर्मादक्ष कृतः कृतः। चतुरात्मा चतुर्बाहुश्चतुर्द्वष्टश्चतुर्भुजः। भाजिष्णु भोजनं भोक्ता सहिष्णु जगतादिजः। अनघो विजयो जेता विश्वनि पुनर्वसुः। उपेन्द्र वामनं पांशुरमोघो सुचिराजितः। अतीन्द्रिय सहङ्ग्रसग्रो भूतात्मा नियमयमः। वेदो वेदं सदा योगी वीरः माधव मधुः। अतीन्द्रिय महामायो महाक्षोभ महाबलः। महाबुद्धि महावीर्यो महाशक्ति महातुतिः। अनिवेश वापुसीमान् अमेयात्मा महादिदु। महाष्टाशो महाभर्ता श्रीनिवासस्थितं सतं गतिः। अनिरुद्ध सुरानन्दो गोविन्द गोविन्दपतिः। मरीचैदा मनोहर्षं सुपनं भुजगतमः। हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः। अमृतः सर्वदुःखिहं सदा सदाता सिद्धिमानस्थिरः अजतुर्मर्षणं शास्त विश्वाताम सुरार्याः गुरु गुरुतमो धामा सत्य सत्य पराक्रमः निमिषो निमिषं स्वागी वाचस्पतिरुदारदिः अग्रणी ग्रामणी श्रीमानेयो नेता समीरणः सहस्रमुद्धा विश्वात्मा सहस्राख्य सहस्रपा आर्वोत्र आवर्तनो निभूतात्मा संवृतः संप्रदनः अहः सर्वतोको वह्निर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदिक्षु कृद्भिः सिद्धि संकल्प साधुर्जन जहानु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट कुच्छि सिद्धार्थ सिद्धि कल्प सिद्धिता सिद्धि साधनः वृषाहि वृषभ विष्णु वृषपा पावा वृषधरः वर्धमान वर्धमानश्च बिभिक्तश्रुतिसागरः सुवज दुग्धर वाग्मी महद्रो वासुदेव नैकरूप बहुद्रूप प्रकाशनः ओजेस्त ज्योतिधर प्रकाशात्मा प्रतापनः रुद्रस्त्रक्षरो मंत्रश्चंद्र चंद्रासु भास्कर धृतिः अमृताश्रुद्भाव भानु ससबिंदु सुरेश्वरः ओषधं जगतस्तेतु सत्य धर्म पराक्रमः भूत भव्य भवत्नाथ पावनलो नलः कामः कामकृत्कान्त कामकं कामप्रद प्रभु। योगादिकृत्यावत्त्वनैकामाय महासनः अदृश्य व्यक्तस्वरूपश्च सहस्रजितन्तजिष्टो विष्टसृष्टेष्ट शिखण्डी नृसिंह क्रोधाः क्रोधकृत विश्वबाहु महीधरः अचित प्रथित प्राण प्राणद वासुबानजः अपान निधिराधिष्ठानम् अप्रमतं प्रतिष्ठितः स्कन्द स्कन्दोधर धूर्य भारद वायुवाहनः वासुदेव बृहद्भानु आदिदेव पुरन्दरः अशोकस्तारणस्तार शूरशौरी जनेश्वरः अनुकूल शतभक्त पत्नी पत्नीभीक्षणः पद्मनाभ रवीन्द्रक्ष पद्मगर्भ शरीरभूत महार्धिरोध भूतात्मा महाखो गरुडध्वजः अतुल सुरभ भीम सामयज्ञ हरिहरिः सर्वलक्ष्यन्यलक्ष्यन्यो लक्ष्मीवान मृत्युञ्जयः विक्षरो रोहितो मार्ग हेतु दामोदरो सहः। महीधरो महाभोग वेगवानमिताशनः। उद्धव भुवनं देवस्ति गर्भ परमेश्वरः। करणं कारणं कर्ता विकर्ता गहन गृहः। व्यवसाय व्यवस्थान संस्थानं स्थानदो ध्रुवः। परति परमस्पष्टस्पृष्टः सुवेक्षणः। रामो विरामो विरजे मार्गो नेयो नेयो नयः। वीरः शक्तिमता श्रेष्ठा धर्म धर्म विदुतमः। वैकुण्ठ पुरुष प्राण प्राणद प्राणव पृथः। हिरण्यगर्भ शत्रुघ्न व्याप्तो वायुरुदक्ष। ऋतुसुदर्शनं काल परमेष्टि परिग्रहः। उग्रस्तावरस्तोरदक्ष विश्वम विश्वदक्षिणः। भाई जी बोलिए दीदी। हाँ हाँ ठीक है। विस्तारस्तावरस्ताणु प्रमाणु बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोग महाधनः। अनिभिन्नस्तविष्टोभ्य धर्मयूपमहामखः। नक्षत्र नेमि नक्षेत्री हेम सीमाहनः। यज्ञ यज्ञ महश्च पुत्रुसत्रस्ततं गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सौव्रतः शुक्मा शोकस सुखदः सुखात्। मनोहरादिति क्रोधो वीरबाहु विदारणः। स्वप्नस्वावशो व्यापी नैकात्मानैककर्मकूत्। वच्छरो वच्छलो वस्मि रत्नगर्भधनेश्वरः। धर्मगो धर्म कुधर्मी सदसत्तक्षरमक्षरम्। अभिख्यातं सहस्रांशु विधाता भूतलक्षणः। कविस्ते नमि स्वस्तः महेश्वरः। आदिदेवो महादेव देवोऽशो देवभृद्गुरुः। उत्तर भूपतिगुप्ता ज्ञानगम्यं पुरातनः। शरीरभूत बुद्भुक्ता रतीन्द्रो भूरि दक्षिणः। सोमपमुतपः पुराजीत पुरुषतमः। विनयोश्चय सत्यसन्धो दासाहर्षस्तत्त्वं पतिः। विजय विनय दासाखी मुकुदमितविक्रमः। अम्भोनिधिरत्नात्मा महादत्ति स्वयनक्तक। अजो महाभर्ष स्वभावोजितमित्रः। प्रमोदनः आनन्दो नन्दनन्द सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य भूतज्ञ मेदिनीपतिः। विपदस्ति दशोदक्षो महाशृङ्ग महावराहो गोविन्द सुषेण कनकागतिः। गोह्य गभीर गहन गुप्तश्चक्र गदाधरः। वेधाश्राङ्गचित्तकृष्ण गूढसङ्कर्षणच्युतः। वरुण वारुण मुख्य पुष्कारभ्यो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णु गतिः सप्तमः सुधान्वा खण्डपशु दारुणः द्राविणाप्रदः दिव्यस्वक्पस्वत् सर्वदृग्व्यासो वाचस्पतिरोयोनिजः विसामाशामं साम निपाणं भेषज संन्यासकुच्छमशान्तो शान्ति परायणम्।